च लक्ष्मी पुनश्च इति कृत्वा नमते देवा इन्दं च नगेश्वरम् जगदुत्तं ततो न देवी विष्णु माया प्रस्तुत्वं देवा च नमो दिव्यै महादिव्यै देवायै सततं नमो नमो भक्तिभद्रायै नेतास्मृतस्मतां रौद्राय नमो दित्यै गौरेत्राय नमो नमः ज्योतिर्चन्द्रकविते च सुखाय सत्यं नमः कल्याणाय परिणातां च विद्यासिद्ध्यकमो नमो नमः नित्य च भुवितं लक्ष्मी सर्वाणि नमो नमः दुर्गाय दुर्गपराय साराय च सर्वाणि ख्याताय तन्मे सिंहं व्योमलक्षणा सत्यं नमः आदीनां संवत्सरक्रमणस्तभ्यत नमो नमः नमो दिव्यै कीर्तं नमो भविष्यतं जयते सर्वदं विष्णुमायति शब्दाय नमस्तस्यै नमस्तस्यै नमो नमः। या देवी सर्वभूतेषु चैत्यरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु निन्दारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शुद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु विद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु निन्दारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। इन्द्रादिपदेत बुद्धां चरितं च या च भूतस्थापने नमस्तस्यै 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 नमो नमः। चिन्तयारूपेण कृत्वा न व्याप्तं स्थिता जगता नमस्तस्यै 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 नमो नमः। सुरासुरेतु सुवर्णशुभां तथा परे सुरेन्द्रदिनेश सविता परत्युनसुगमतनिषु शुभानि च भद्रायं च पद यस्तं संसदं चौर्वृतिस्त रस्मावीरि सातकं जनकं रत्नातले सौत्यं हितै च सर्वापदौ च भक्तिर्भूषितां ऋषिवाचा एवं दशं देवानां तत्र पार्वती न यस्रौण ततो देवी निर्वृतं न जमन्विदौ शिक्षाणां समन्विधेन सावृजेतनानि तसूरासुरेन्द्र शृण्वत्कान् शक्तं च समन्विते तत्तोणे भक्तं क्रियन्ते विक्रम च भविष्यता देवी वसमेत शृण्वत्कान् संवत्समाजने च संवत्सा च पराजितेन आदिवसु सुमेश्वरे कृत्यां च स्थितं महाराजं भक्तेन हिमाचलं नैव तथा परिकृतं च दृष्ट्वानं ज्ञानं ज्ञानरूपे कर्तृं देवी कृतं च सुरेश्वर स्त्री त्वं दृष्टानां समविदे सातिष्ठं च दज्जानां तां भगवती सदानां त्रैलोकस्य तु समस्थितेव सम्प्राप्तं च वाञ्छिनादि गिरिये एरावतं समानियोत जगदामुरात्मना। प्रयुज्यं तथा चैव सर्वायं च वेदं च भविष्यता संकीर्णं बीजं प्रदानं मृत्युं च परमेश्वर।